महादेवाय नमः गौरीलाय नमः विष्णवे नमः मनोजोदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शंकरशनाय नमः वासुदेवाय नमः धैर्यनाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः दक्षिणाय नमः नरसिंहाय नमः नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः उत्तिष्ठन्तः भद्रचाचाः यज्ञपं बालकाः येतेषां विरोधिनां ब्रह्मक्रमतमारभेदे त्वं भोगं भुवः ॐ स्वाहा ॐ जनाः मन्तपः ॐ सत्यं दृक्षविद्योगैतेन्यं भगवो देवसुतिमहितिवदनः प्रचोदयात्वमापो ज्योतिरसमृतं ब्रह्मभोर्गोऽक्षरं श्रीभगवदाग्नेय भगवत्प्रीतरञ्जुमेशोभने द्वितीयमुहूर्ते श्रीमहाविष्णुराज्ञेय गौतमस्य ब्रह्मः द्वितीयवादिश्वरवराहकल्पे दैवत्वनन्तरे कलियुगे ब्रह्मपादे जम्बूद्वीपे भगवस्य भद्रकण्डे मेरोहरचिन्तागे श्रीचरस्य वायुदिग्भागे महाअद्योर्मध्ये श्रीरश्मिवर्तमानं व्यावहारिक चान्द्रमायण श्रीभ्रमणां संवत्सरे शुभपक्षे शुभदिवसुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं विधिष्ठायां स्यात् शुभऋतौ यजमानस्य गोत्रस्य नमस्य गौतमस्वर्गस्य गोपालाचरणं दत्तवचनं निशयामिनां निषधामिनं सहकुर्मनं गौतमस्वर्गस्य मणिरामाचरणं निश लक्ष्मणसमानं सहकुर्मनं गौतमस्वर्गस्य विष्णुमाचरणं निश सूर्यमणिनं निश ऐश्वर्यनं निश हेमन्तं सहकुर्मनं ब्रह्मस्वर्गस्य अमरदीपं निश्य कल्याणं निश्य अशतलक्ष्मणं निश ऋतिकानं निश्य सहकुर्मनं जनार्दनगोत्रस्य अशोकरणं निश लक्ष्मीवनं सन्तोषमालं समर्पितं कार्तिकेयनं च पावकेयनं स्वातिनं सहकुर्मनं उपैरवद्रस्य अशोकयतनं निश रूपायणं निश कौशिकयतनं निश सुरकेतनं निश सहकुर्मनं सुपर्णसुवर्णचन्द्रमणिनं च चन्द्रमूर्तिनं निश वैशेषं सहकुर्मनं पालप्रवर्तस्य वेङ्कटगमनारिणं श्रीदेवनं साईमानसेनं साईमनोजनं सहकुर्मनं शिरसरवर्तस्य नारायणनन्देस्य अन्नपूर्णशिवानन्दनं कृष्णान्दनं सहकुर्मनं विघ्नवरवर्तस्य शरदचन्द्रारिणं चोट्यानं निश विकानं निश भगवान्नं शोभानं सहकुर्मनं विकानं सहकुर्मनं पूर्णवर्तस्य आश्वर्धनेनं निश मनीषनं रघुमणिनं श्रीमतिनं सहकुर्मनं सांख्यानवर्तस्य श्रीचरणं निश विजयलक्ष्मणं निश श्रीकान्तं निश रोशनं निश वधिकानं निश श्रीनाथं निश वेङ्कटसेवन्तिनं निश सहस्रं निश धनुकुर्मनं सात्विकं सहकुर्मनं कृष्णपुरस्य मुखे चेतिनं निश विकासं निश अभिषेकं निश सहकुर्मनं चित्पुनर्वद्रस्य महिपर्यटं निश मन्त्राणां निश ऐश्वर्यं निश लोकनं निश सहकुर्मनं सौरसेनवर्तस्य मनोचारिणं निश सुधाकरं निश कृष्णनं निश बालाजीवेङ्कटं सहकुर्मनं दामोदरवर्तस्य वेङ्कटरमणं निश लक्ष्मीनं निश सहकुर्मनं अपोनसवर्तस्य वंशीकृष्णं निश हिमदनं सहकुर्मनं वैद्युतीमहाराजवर्तस्य विजयकुमारं निश कल्याणं निश विष्णुमालिकां निश लवान्कल्याणं सहकुर्मनं विभ्रचट्टवर्तस्य विकासं निश पावनेनं निश लक्ष्मीसेनं निश वैभवं सहकुर्मनं नक्षत्रवर्तस्य बालशङ्करनायनं निश अनितानायनं निश रवि आनन्दनायनं निश निजनायनं सहकुर्मनं गुरुबालभद्रस्य मल्लेशनं निश नागमणनं निश परमेश्वरं साहित्यनं निश माधवनं सहकुर्मनं विपुलभद्रस्य राघवेन्द्रसंजीवनं निश मुनिकानं निश नारायणं निश वेङ्कटरमणं निश श्रावणं सहकुर्मनं चन्द्रभद्रस्य नरेशं निश नागराजनं निश मनीषतं तत्तिमन्तमन्नकं समरमनं सहकुर्मनं वैभवभद्रस्य बाबुराणं निश शिवकुमारं कृष्णकर्णं निश विजयकार्तिनं दीप्तिमानं क्रियानं रोहितनं सहकुर्मनं वसुदेवभद्रस्य सत्यनारायणं चन्द्रकर्णं रवीन्द्रकुमारं सनीतानं सहस्रं दक्षिण्यानं सहकुर्मनं यादवभद्रस्य मोहनजनं निश बाणेनं निश ऋषिकेशनं सहकुर्मनं श्रीनिवासभद्रस्य वेणुगोपालजनं निश उमादेवीनं निश हर्षवर्धनं निश हरिवर्धनं सहकुर्मनं वसुबनेलभद्रस्य शिवप्रसादनं निश स्वाधीनं निश गौरीजनं सुपरानं च वेङ्कटरमणं सहकुर्मनं भारतभद्रस्य कल्याणं शेषानं च वेङ्कटश्रीकान्तं सहकुर्मनं कौण्डिन्यभद्रस्य नरेन्द्रगौणं निश निधनं निश शिशुधरगौणं श्रीशुनचरितानं राजकीय बुद्धिकरं च विनयकुमारगौणं सवन्तिकरं सहकुर्मनं कौण्डिन्यभद्रस्य श्रीधरगौणं च रहितनं निश राधिकानं सौम्यानं च विजयसाईगौणं श्राव्यानं सहकुर्मनं कौण्डिन्यभद्रस्य नागभूषणगौणं निश स्वरूपिणं निश साईजयगौणं संगीतनं सहकुर्मनं गिरिराभरणभद्रस्य वेङ्कटराममूर्तिनं शरणानं निश फल्गुणं निश सहकुर्मनं रामानुजकोटिनं सन्दीपनं निश श्रावणं शनियान्तनं सहकुर्मनं आश्वनवनमठस्य नागराजनं निश श्रीराधनं निश शिवकुमारं साकंस्यां सहकुर्मनं
रविकुलगोत्रस्य चन्द्रमौळिनाम्निस्य वपरा देवीनाम्निस्य पृथ्वीनाम्निस्य पुष्परान्त निर्वेदनं धनकुलमन् नागस्यपत्नस्य शान्तिस्वरूपार्गणाम्निस्य प्रवालिनाम्निस्य धनकुलमन् वेदनकुलगोत्रस्य ईश्वरनाम्निस्य सत्यवतनाम्निस्य लोकेश नलितानाम्निस्य गुरुचरनाम्निस्य मुखेश मिहिरानाम्निस्य किशोरनाम्निस्य श्रीलकनाम्निस्य निखिलानाम्निस्य लिखितानाम्निस्य गान्धिनाम्निस्य नीतरविद्यश्रेणं धनकुलमन् आत्रेयगोत्रस्य सूर्यनारायणमूर्तिनाम्निस्य गरुडशयनं धनकुलमन् कौण्डिन्यगोत्रस्य काकराजनाम्निस्य सिंहनाम्निस्य विक्रमं गायत्रीधनं धनकुलमन् उपनयनगोत्रस्य शिवशंकरेण जोषणं सहिष्णुनन्दनं धनकुलमन् तिलकरगोत्रस्य गोकुमारनाम्निस्य पद्मावती किरणमयनं सालिनं धनकुलमन् वरिष्ठमहागोत्रस्य किरणकुमाराम्निस्य प्रियांकनाम्निस्य विचित्रं जयरामनं धनकुलमन् दक्षिणमहागोत्रस्य शङ्करनं लक्ष्मीदेवीनं मनोहरं बालमुदिनं वीरानं गौतमं धनकुलमन् आर्कण्यगोत्रस्य अच्युतं सुवनं संवेदनं चरितं धनकुलमन् भारतरसगोत्रस्य सामशव विभक्नस्य शैलजनाम्निस्य श्राव्यानं श्रुतिनं प्रभादेवीनं धनकुलमन् वरिष्ठमहागोत्रस्य साइन्द्रनाम्निस्य श्रावणनाम्निस्य श्रीहानं धनकुलमन् आर्कण्यगोत्रस्य राममोहनानं श्रीकानं शैलीक्षणं गिरिदिनं धनकुलमन् चिन्दगोत्रस्य चिन्ताश्रमानं ललितं वेङ्कटरमणं धनकुलमन् गौतमगोत्रस्य पट्टाभिरामाचरणाम्निस्य माधवनं धनकुलमन् भार्गवगोत्रस्य रविचन्द्रनाम्निस्य रामालयानं धनकुलमन् माधवगोत्रस्य हेमवंशनाम्निस्य लक्ष्मीदेवी लक्ष्मीदर्शनं धनकुलमन् माधवगोत्रस्य रवीन्द्रनाथनाम्निस्य सुबन्निहारकरणं कार्तिकरत्न आलम्बरं नागदर्शनं धनकुलमन् कश्यपगोत्रस्य अनन्तरं रविचन्द्रनं धनकुलमन् कश्यपगोत्रस्य प्रवीणकुमारनाम्निस्य अमानस्य ऋतिकनाथं मानसिकं धनकुलमन् मुख्यं वेडगोत्रस्य गौरवञ्जली बायनाम्निस्य भाग्यानाम्निस्य श्रीनिवासनं कवितानं सिद्धार्थनं धनकुलमन् गौतमगोत्रस्य इंदिराबाईनाम्निस्य मोहनशिवकुमारनं सूचनं अभिषेकं धनकुलमन् पुलिगोत्रस्य राजेन्द्रनाम्निस्य निर्मलानन्द विदेशं गणेशं धनकुलमन् वरसरगोत्रस्य अभिषेकं रेणुकानं मैत्रियानं धनकुलमन् भारतगोत्रस्य सत्युषं कुमारं विनायकं धनकुलमन् मार्कण्डेयगोत्रस्य श्रीकान्तनाम्निस्य महेश्वरं महेश्वरं महाराष्ट्रं धनकुलमन् सोलरगोत्रस्य विश्वनाथ दत्तात्रेयनाम्निस्य इंद्रानाम्निस्य श्रेयांशनाम्निस्य नितीशयानं धनकुलमन् पशुपतिगोत्रस्य अशोककुमारं शारदा महेशं विक्रयणं ध्यानं दिव्यं धनकुलमन् पाण्डवगोत्रस्य बालकृष्णनाम्निस्य इन्द्रनाम्निस्य वीरजनाम्निस्य तेजस्विनाम्निस्य मेधस्विनं देवालयं धनकुलमन् बडवेश्वरस्य मुख्यवतीदेवीनाम्निस्य मणिकुमारस्य श्रीवर्णं कृष्णां चन्द्रनाम्निस्य पार्थसारथनाम्निस्य रमेश पार्थनाम्निस्य श्रीरङ्गं सहगुरुगोत्रस्य ध्यानं देवनाम्निस्य वरलक्ष्मीनाम्निस्य वाणीचन्द्रनाम्निस्य नागराजयादनं धनकुलमन् पोलमालगोत्रस्य रोशनाम्निस्य इन्दुनाम्निस्य अक्षतानाम्निस्य निष्ठानां धनकुलमन् अन्नगुणगोत्रस्य साईकिरणाम्निस्य प्रतिपानं षण्मुखनन्दनं धनकुलमन् पोतरगोत्रस्य नरसिंहनाम्निस्य विजयलक्ष्मीनाम्निस्य चन्द्रशेखरं रतनं धनकुलमन् पोतरगोत्रस्य गीतश्रीनाम्निस्य राजुनाम्निस्य चन्द्रहास्यनाम्निस्य पुनर्रविनाम्निस्य धनकुलमन् भारतगोत्रस्य रतन पालनाम्निस्य संजय राजनाम्निस्य ऐश्वर्यं मजितं कार्तिकेयराजनं धनकुलमन् जुमलग्निगोत्रस्य शंकर रावनाम्निस्य शोभा राजनं शिवकुमारं राधिकानं गायत्रीनं महेशं प्रियानं धनकुलमन् कौण्डिन्यगोत्रस्य जयराम गौडनाम्निस्य रायनाम्निस्य अरुणकुमारं निकेतनं अश्वत्थानं धनकुलमन् चन्द्रपालगोत्रस्य हरिपुत्रत्रेकाम्निस्य देवदेन्द्र प्रशान्तकर्मेन्द्रं धनकुलमन् परशुरामगोत्रस्य जयकुमारं रघुवीरनं मारुतनं मारीनं धनकुलमन् कौण्डिन्यगोत्रस्य वासुगौडनाम्निस्य कल्याणाम्निस्य प्रथमनं ज्येष्ठनं धनकुलमन् माणिक्यगोत्रस्य हनुमन्तनाम्निस्य लक्ष्मीनाम्निस्य पार्थनाम्निस्य स्वातिनाम्निस्य रुक्मिणीनाम्निस्य आदित्यनं धनकुलमन् राजनगोत्रस्य रविचरणनाम्निस्य लावण्यनाम्निस्य दीपकनाम्निस्य पवनं सिद्धचरणं धनकुलमन् सनातनगोत्रस्य लोकश्रीनाम्निस्य शरणनाम्निस्य वेन्नरानाम्निस्य देवमानाम्निस्य धनकुलमन् नूनगोत्रस्य कोटेश्वर रावणाम्निस्य देशकुमारस्य वेङ्कटसायिनां दर्शितानं धनकुलमन् गार्गीगोत्रस्य अंजनं रविनांच भास्करं धनकुलमन् पालकैगोत्रस्य सोमयनांच रूपादेवी श्रीनाम्निस्य निदेशनं धनकुलमन् शिवगोत्रस्य साईकिरणाम्निस्य हेमलतानाम्निस्य शैलजनांच पद्मानं धनकुलमन्
मुद्रपालगोत्रस्य सुधाकरेट्टनन्दस्य निरोधनन्दस्य श्रीकृष्णनन्दस्य हरिजन परादेवनं मयूखनं सहकुर्मन् नवगोत्रस्य वरुणकुमारेट्टन कृष्णवन्तनेटमन्येन मदन मोहनदत्त बुलकदेवनं सहकुर्मन् भवनगोत्रस्य नन्दक्रमोनन्दस्य राजेश्वरनन्दस्य हर्षवर्धनगोणं सहकुर्मन् सिद्धार्थ सनातनगोत्रस्य सिद्धार्थनन्दस्य वेदश्वरनन्दस्य शोभारेट्टन सहकुर्मन् मोदनगोत्रस्य राम गोपालरेट्टनन्दस्य श्रवणनन्दस्य गोवर्धन रेड्डिनन्दस्य विजयलक्ष्मणं सहकुर्मन् मार्कण्डेयगोत्रस्य वेणुगोपालनन्दस्य वाणीश्रीनन्दस्य विनीतं दत्तचरणं सहकुर्मन् कुर्मलगोत्रस्य अच्युतरेड्डिनन्दस्य पद्मनन्दस्य राजेश्वरीनन्दस्य अमृतानन्दं सहकुर्मन् पेदपालगोत्रस्य रविशङ्करनन्दस्य उमा महेश्वरनं विजयलक्ष्मणं सहकुर्मन् विशिष्टगोत्रस्य विश्वनाथ रवीन्द्रनन्दस्य जवानन्दवेदनन्दं सहकुर्मन् भारतगोत्रस्य मधुनारायणनन्दस्य निखिलानन्दं सहकुर्मन् गात्रगोत्रस्य रमादेवीनन्दं मनोदनं सूर्यरावनं सहकुर्मन् सौंदर्यगोत्रस्य श्रीहरिहर भास्कर प्रलम्बशर्मानन्दस्य मीनाक्षी देवीनन्दस्य तेजस्वरं सहकुर्मन् टङ्कुटगोत्रस्य संतोषरेड्डिनन्दस्य यशस्वीनन्दस्य अंजलिरेड्डिनन्दस्य रजतरेड्डिनं सहकुर्मन् कौण्डिन्यगोत्रस्य वासन्तगौडनन्दस्य साईकृतं दीपनं लक्षितं सावित्रिनं सहकुर्मन् सिंहगौडगोत्रस्य वीरप्रेमरेड्डिनं श्रीधरनन्दस्य आरक्षणनिर्वाणं सहकुर्मन् शिवगोत्रस्य निखिलकुमारं चलानं सूर्यकुमारं कार्तिकेयनं सहकुर्मन् नागेंद्र महर्षि अजित कुमार महेश्वर देवानंद गौतम कुमार सहकुर्मन् गौतमगोत्रस्य फणिकुमारनन्दस्य सौजन्यनन्दस्य वेङ्कटनागेशं सहकुर्मन् सूर्यपडगोत्रस्य राजेन्द्रनन्दस्य सुरेखानन्दस्य शिवरामेश्वरनन्दस्य श्रुतिनन्दस्य बालाजीनन्दस्य कलावतीनन्दस्य सहकुर्मन् नन्दगोत्रस्य वीरवेङ्कटसत्यनारायणवर्मनन्दस्य बालेनन्दस्य श्रीधरवर्मनन्दस्य लक्ष्मीकृतं एयनं ऋषिनं सहकुर्मन् वसिष्ठगोत्रस्य वेङ्कटशोभराजनन्दस्य तिरुपतिदेवनं मध्यमं सहकुर्मन् देवगोत्रस्य जगन्मोहननन्दस्य सावरणं साईमानसनं भारतीनं सहकुर्मन् राजनगोत्रस्य श्रीकल्याणनन्दस्य सुधारणं श्रीवैष्णवनन्दस्य रेणुगोत्रस्य अश्विनलेटनन्दस्य पावननन्दस्य टीलेटन लियानशनं सहकुर्मन् बेदरगोत्रस्य राकेशनं सहकुर्मन् कोणालगोत्रस्य दुर्गाप्रसादनन्दस्य सुब्बलक्ष्मणनन्दस्य यशवन्तवेङ्कटसाईकुमारस्य शान्ति गौरीप्रेम सहकुर्मन् सुवर्णगोत्रस्य अग्निमित्रनन्दस्य श्रुतिनन्दस्य आरुष्टनन्दस्य ज्ञानेश्वरस्य रत्नमारणं सहकुर्मन् परिगोत्रस्य अरुणकुमारनन्दस्य पवित्रं गुणार्जनं गुणवर्धनं सहकुर्मन् परिगोत्रस्य अनिलकुमारनन्दस्य सत्यस्वप्ननन्दस्य सुदीक्षं सुवंशिकं चन्द्रकरणं सहकुर्मन् श्रीगोत्रस्य मोहन रेड्डिनन्दस्य दुर्गानन्दस्य श्रीलवणेत्रनन्दस्य श्रीलक्ष्मण राजारेड्डिनं सहकुर्मन् कमण्डलगोत्रस्य अंगीगुणस्य मंगमानं सैरमणं तिरस्करं सहकुर्मन् चित्रगोत्रस्य वेङ्कटपुरीशरं कार्तिकनन्दस्य मधुरमानस्य महालक्ष्मी साईकृतिनन्दस्य श्रीनिवास रवणन्दस्य सत्यवतीनं सहकुर्मन् कापडवेङ्कटस्य राजेनन्दस्य अंजन्मनन्दस्य कृष्णनन्दस्य गंगामणिनं श्रीगन्धं मणिनं ज्योत्सनं सहकुर्मन् पश्चिकामगोत्रस्य राधाकृष्णनन्दस्य मदनं दीपकनन्दस्य वैशरणस्य वेङ्कटरमणं दीपनं सहकुर्मन् वसुरेड्डिगोत्रस्य श्रीकान्तनन्दस्य ममतानन्दस्य श्रेयानन्दस्य मुकुन्दं मनोरधनं सहकुर्मन् कौण्डिन्यगोत्रस्य श्रीनिवासनन्दस्य कृष्णकुमारनन्दस्य ऋषिकेशनन्दस्य श्रीलक्ष्मीनन्दस्य नवीननन्दस्य अभिज्ञानं सहकुर्मन् जयशेखरगोत्रस्य चन्द्रशेखररेड्डिनन्दस्य माधुरीनन्दस्य साईकृष्णरेड्डिनन्दस्य वज्रमणं सहकुर्मन् पार्वतीगोत्रस्य पुल्लयनन्दस्य हेमलतानन्दस्य सिद्धार्थसाईचन्द्रनन्दस्य भार्गवीनन्दस्य चारुहासिनन्दस्य सहकुर्मन् कौण्डिन्यगोत्रस्य श्रीधरगौडनन्दस्य अजितानन्दस्य अशपटिनं परिणयनं सहकुर्मन् निजगोत्रस्य प्रभाकरेड्डिनन्दस्य वालेश्वरनन्दस्य नाग ईश्वररेड्डिनं सहकुर्मन् कौण्डिन्यगोत्रस्य ऋषिमानन्दस्य सुमित्रनं दक्षिणवचनं गीतनं वेदनं आराध्यनं सहकुर्मन् परिगौडगोत्रस्य दुर्गा वेङ्कटेश्वरनन्दस्य वेङ्कटरत्नं नवेशं सहकुर्मन् सनातनगोत्रस्य श्रीनिवासनन्दस्य पूर्णिमानन्दस्य राहुलनन्दस्य रमेशनन्दस्य सहकुर्मन् बलचक्रगोत्रस्य वेङ्कटेश्वरनन्दस्य लक्ष्मीनन्दस्य वेङ्कटसाईचन्द्रनन्दस्य सहकुर्मन् मुरापरगोत्रस्य विजयकुमारनन्दस्य नागलक्ष्मणनन्दस्य संतोषकुमारनन्दस्य मनोषनन्दस्य सानिनन्दस्य श्रीराम साईकृतं राजेश्वरनन्दस्य सहकुर्मन् गुण्डगोत्रस्य नागराजनन्दस्य कृष्णवेणनन्दस्य विनीतानन्दस्य अक्षितं ददमानं सहकुर्मन् जिलाविलगोत्रस्य श्रीनिवासरावणन्दस्य रणलक्ष्मणनन्दस्य आदित्यनन्दस्य पार्थसारथनं सहकुर्मन्
गोत्रस्य सुनीलनन्दस्य श्रीकरानन्द धीरजन संजनं सहकुटुम्बनं वेंकटेश गोत्रस्य विजय गोपालं रविकुमार शरचन्द्रनं नाशन विद्यानिधनं सतीश्वर गोत्रस्य नागभूषणं नन्दस्य रेड्डिनन्दस्य वीरेन्द्रं समाश्रनं आश्रितं मनीषं आद्यनं मयानं सहकुटुम्बनं वेदगोत्रस्य कुमार बाबुनन्दस्य प्रशांत कुमार वेंकटनन्दस्य आनन्दमनं सहकुटुम्बनं संगमगोत्रस्य मैसूरनन्दस्य पद्मनन्दस्य हरिप्रसादनन्दस्य मंजनं वेंकटनन्दस्य चंद्रप्रकाशं चंद्रप्रकाशनन्दस्य ज्योत्स्नप्रियानन्दस्य देवीशनं सहकुटुम्बनं पैडिपालगोत्रस्य अमरेन्द्ररेड्डिनन्दस्य लिंगारेड्डिनन्दस्य वसुमतीनन्दस्य विजयभास्कररेड्डिनन्दस्य हरिप्रियानन्दस्य नन्दिरेड्डिनन्दस्य नन्दिरेड्डिनं सहकुटुम्बं गिरिशेट्टगोत्रस्य किरणकुमारनन्दस्य माधवीनन्दस्य चिन्मयादित्यनन्दस्य लिंगमनन्दस्य सुभद्रनं सहकुटुम्बं कान्तारगोत्रस्य लिंगमनन्दस्य लावण्यनन्दस्य रञ्जनानन्दस्य मणिहासं सहकुटुम्बं चंडीश्वर गोत्रस्य विवेकानन्दस्य लीलावर्धनस्य विक्रान्तनन्दस्य वर्धनं मनसः मैथिल्या सहकुटुम्बं वेणुलगोत्रस्य माधवीनन्दस्य सहकुटुम्बं कराडिगोत्रस्य शेखरं सरळजर दीक्षां सहकुटुम्बं कपिलमहाश्वत्रस्य राजेश्वरस्य पुष्पानन्दस्य अभिषेकनन्दस्य श्रुतिप्रियानं सहकुटुम्बं मात्रेगोत्रस्य वेंकट गोपाल विष्णुमूर्तिनन्दस्य सत्यबालनागसुन्दरिनन्दस्य वेंकटसूर्य अच्युतराम सुब्रह्मण्यस्य लीला हरिप्रियानं सहकुटुम्बं मार्कण्डेयगोत्रस्य श्रीनिवासनन्दस्य आरतिनंद रश्मिकानं सहकुटुम्बं पश्चिमगोत्रस्य साईनाथनन्दस्य माधवनं सहकुटुम्बं करान्तगोत्रस्य धर्मेन्द्रनन्दस्य शोभानन्द अक्षितं राधिकानं सहकुटुम्बं पैडिपालगोत्रस्य राधाकृष्णानन्दस्य वेंकटरमणनन्दस्य दुर्गालक्ष्मीनन्दस्य मणिकण्ठनन्दस्य नागलक्ष्मीनं सहकुटुम्बं मार्गोत्सवस्य भार्गवोत्सवस्य वंशेक्षणं ललितानन्दस्य सहकुटुम्बं गजगोत्रस्य भट्टाभिरामनन्दस्य बालसरस्वतीनन्दस्य रविकुमारनन्दस्य लक्ष्मीनन्दस्य आदित्यरामनं सहकुटुम्बं वैसलगोत्रस्य नरसयनन्दस्य ललितानन्दस्य वरुणकुमारनन्दस्य अरुणनन्दस्य वन्दनानं सहकुटुम्बं नक्षत्रगोत्रस्य सुब्रह्मण्यनन्दस्य पल्लवीनन्दस्य नव्यश्रीनन्दस्य साईचरणं सहकुटुम्बं मीनापुरगोत्रस्य श्रीनिवासन दिव्यानं वरुणदीनं सहकुटुम्बं चंडेश्वरगोत्रस्य अशोकनन्दस्य प्रेमलतानन्दस्य राहुलनन्दस्य राकेशनन्दस्य श्यामनन्दस्य निर्मलाकुमारिनं दिवाकरं अनितरं सहकुटुम्बं बसवेश्वरगोत्रस्य रमेशकुमारं सुवर्णं कार्तिकं सहकुटुम्बं आत्रेयगोत्रस्य आदित्यनिहारिकनं सहकुटुम्बं जयगोलगोत्रस्य श्रीधरनन्दस्य प्रसन्नलक्ष्मणन्दस्य संतोषदीनन्दस्य जयश्रीनं सहकुटुम्बं चूडोलगोत्रस्य महेन्द्र यादवनन्दस्य कुमारनं त्रेहणं सहिषणं मनुष्यं अधिकारिणं भद्रानं सहकुटुम्बं भविगोत्रस्य अलोककुमारं संगीतकुमारनन्दस्य कुमारिनं दिव्यानन्दं सहकुटुम्बं श्रीवत्सगोत्रस्य शैलकुमारनन्दस्य उषानन्दस्य महाजनं सन्दीपनं सहकुटुम्बं सनातनगोत्रस्य बालयनन्दस्य जनाबाबुनन्दस्य आनन्दनन्दस्य सौजन्यनन्दस्य तनुश्रीलक्ष्मीनन्दस्य नवमिकाश्रीलक्ष्मीनं सहकुटुम्बं वेदरसगोत्रस्य रामकृष्णनन्दस्य सीतालक्ष्मीनन्दस्य श्रीलक्ष्मीनन्दपुरणं सहकुटुम्बं आर्यकुमारगोत्रस्य वेंकटस्वामिनन्दस्य पद्मावतीनन्दस्य नित्यश्रीनन्दस्य आदित्यनन्दस्य कुञ्जम्मनं वेंकटपरं सहकुटुम्बं आनन्दगोत्रस्य कटनन्दस्य राजेश्वरनं सहकुटुम्बं अक्षरगोत्रस्य नरसिंहगौडनन्दस्य स्वप्नानन्दस्य लक्ष्मीकान्तनन्दस्य हेमन्तनन्दस्य लक्ष्मणनन्दस्य साईशरदनं सहकुटुम्बं वेदिरेकगोत्रस्य वेंकटेशनन्दस्य श्रीदेवीनन्दस्य अन्वितानं सहकुटुम्बं देशलगोत्रस्य राघवेश्वररावनन्दस्य रमादेवीनन्दस्य रविकृष्णनन्दस्य जयादेवीनन्दस्य तन्मीनागसायीश्रीनं सहकुटुम्बं लुम्बिचिकलगोत्रस्य वेणुमाधवनन्दस्य मोहिनीशान्तिनन्दस्य नित्यसायीश्रीनन्दस्य देवसायीश्रीनं सहकुटुम्बं मन्त्रेश्वरस्य श्रीनिवासनन्दस्य मंजुलानन्दस्य साईकृष्णनन्दस्य अखिलानं सहकुटुम्बं काशीश्वरस्य नितिनन्दस्य अनुशानं सहकुटुम्बं गालपलगोत्रस्य महेन्द्रनन्दस्य गीतानन्दस्य ऋषिकेतं सहकुटुम्बं जण्डोश्वरस्य रविनन्दस्य राधिकानन्दस्य अविनाशनन्दस्य वीरस्वाम्यस्य लक्ष्मणं सहकुटुम्बं शिवगोत्रस्य शङ्करनन्दस्य नीलधरनन्दस्य ओंकारनन्दस्य शिवरणं सहकुटुम्बं पुनिगलगोत्रस्य वेंकटानन्द सतीशनन्दस्य यतिराज श्रीनिवासनन्दस्य मोहिनन्दस्य सहकुटुम्बं बैडिपालगोत्रस्य कोटवीरवेंकटसत्यनारायणवर्मनन्दस्य श्रीलक्ष्मीनन्दस्य साईदुर्गाप्रसादनन्दस्य वेंकटतेजानं सहकुटुम्बं नागेश्वरगोत्रस्य श्रीनिवासनन्दस्य स्वात्र्यानन्दस्य मधुरनं सहकुटुम्बं सत्यकामनन्दगोत्रस्य भानुप्रकाशनन्दस्य रेखानन्दस्य योगान्तनन्दस्य बन्धुनन्दस्य भाग्यमानं सहकुटुम्बं अक्षन्तरगोत्रस्य भिक्षपदं सुब्रह्मण्यं सहकुटुम्बं साईकुमारं प्राचीनं सहकुटुम्बं गार्गीगोत्रस्य श्रीनिवासं वसन्तं निहिता नित्यञ्जनं सहकुटुम्बं घनापुरं गोत्रस्य साईनन्दस्य लक्ष्मीनन्दस्य हेमन्तप्रसादनन्दस्य साईगणेशं संगीतं सहकुटुम्बं गौण्डगोत्रस्य
పారిజాత నమ్మేశ వెంకటేశ్వర నమ్మేశ మంజుల నమ్మేశ లక్ష్మీ ప్రసన్న మనం చెప్పండి అక్కడ పెట్టరు లోపల పెట్టరమ్మా లోపల బెటర్ అంతే పూలా కొబ్బరికాయ అంటే వెంకటేశ్వర గోత్రస్య వెంకటరెడ్డి శ్రీదేవి నందు మంగళజనం సహకుటుంబానం రేచంద్ర గోత్రస్య రాఘవేశ్వరరావు నమ్మిస రమాదేవి నమ్మిస రవీశం దేవదేవం ధనునాగ సహించడం సహకుడు బ్రహ్మచక్ర గోత్రస్య వేణుమాధవ నమ్మిస్య మోహనేశ్వర నిత్య సహించడం జయదేవ సహించడం సహకుటుంబానం మనందృష్ గోత్రస్య శ్రీనివాస నమ్మిస మంజుల నమ్మిస సాయి కృష్ణం సఖిలానం సహకుటుంబానం కశపుర జ్యోతిరస్య నిఖిలం అనుచనం సహకుటుంబానం బాలకుల గోత్రస్య మహేంద్రుడం గీతనం శ్రీకరణం సహకుటుంబం చంద్ర జ్యోతిరస్య రవీనామేశ రాధికానామేశ అవినాష్టామేశ వీరస్వామి లక్ష్మీనారాయణ సహకుటుంబం శివగోత్ర శంకర శేజనం ఓంకారం చివరణం సహకుటుంబం పొడిగిర గోత్రస్య వెంకటనారాయణ నిద్రాశ్రయం మోహన సహకుటుంబం బయట గోత్రస్య నాగేశ్వర గోత్రస్య శ్రీనివాస నందిస్య స్వాతి రడినందిస్య పూజరుతుంది 10 నిమిషాలు వెయిట్ చేయాలి శ్రీనివాస నందిస్య స్వాతి రమేశ్వర మహిళ సహకుటుంబం సత్యం గోత్రస్య బాలువికాసాందిస్య నాగాయకానాందిస్య యోగాన్పణందిస్య పాండవులాందిస్య భాగ్యమానం సహకుటుంబానం అక్షిద్రగోత్రస్య భిక్షభాజనం సత్యమానం శ్యామకుమారన్ సాయికుమారన్ స్వాతినం సహకుటుంబం లైంగికగోత్రస్య శ్రీవాన్ మహంత నిహిత నిజంజనం సహకుటుంబం గణాపరమోత్రస్య కౌణినిమోదస్య ప్రదీప్ నందిస్య పద్మావతినందిస్య వాసంతినం బాలమహేశం సహకుటుంబం ఎండమహాచోత్రస్య వినోదం అర్జనం సహకుటుంబం ఉపేనగోత్రస్య రాజేంద్రలందిస్య మిహిర్లం సౌచారం అర్జనం సహకుటుంబానం గోత్రస్య వాణినందిస్య మోహన్ నందిస్య సహకుటుంబానంది యోగేష్ నందిస్య శ్రీనాథ్ నందిస్య వంశీధర్ నందిస్య సహకుటుంబానం శ్రీ భగవతాగ్నేయ భగవద్రీతిరుంద సాయం ఓం జ్ఞానం సర్వమంగళమాంగళ్యే శివే సర్వార్థకే శరణ్యే త్ర్యంబకే నారాయణవశం శ్రీమాత్రమ జయమిఖ్యం ఆవాహయ సింహాసనాలు అక్షతానోడ్యాం పాదయో పాదయోర్వర్తయం అర్ఘ్యనోడ్యాం ముఖ్య శ్రీమాపేతార్థం అలంకరణార్థం పుష్పందం ప్రియదం శ్రీమాత్రమ నానావిధ బ్రహ్మణపత్రవశ పూజాకృష్య ఓం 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 ప్రకృత్యై నమః వికృత్యై నమః విద్యాయ నమః శ్రద్ధాయ నమః విభూత్యై నమః సురభ్యై నమః పరమాత్మకాయ నమః వాచాయ నమః పద్మాలయాయ నమః పద్మాయ నమః శ్రీయ నమః స్వాహాయ నమః స్వధాయ నమః సుధాయ నమః అన్యాయ నమః హిరణ్మయాయ నమః లక్ష్మీ నమః నిత్యకృష్ణాయ విభావర్తే నమః ఆదిత్యాయ నమః వృత్యాయ నమః నిత్యాయ నమః వసుదాయ నమః వసుదాయ మోహనాయ నమః కాంతాయ నమః కామాక్షయ నమః క్రోధసంభవాయ నమః గవరాయ నమః ఉదయ నమః నాగాయ నమః లోకాయ నమః హరివల్లభాయ నమః అమృతాయ నమః నిత్యాయ నమః లోకశోక వినాశిన్యాయ నమః ధర్మజయాయ నమః కరుణాయ నమః లోకమాత్రే నమః పద్మప్రియాయ నమః పద్మహస్తాయ నమః పద్మాక్షయ నమః పద్మసుందరీ నమః పద్మభవాయ నమః పద్మప్రియ పద్మాపరే నమాయ నమః పద్మవారాయ నమః దివ్యాయ నమః పద్మకన్యన్యాయ నమః పుణ్యగంధాయ నమః దుర్గసునాయ బుద్ధాయ నమః ధర్మాయ గంగాధరాయ నమః చంద్రాయ నమః ఇంద్రసహోదరీ నమః చిత్రపూజాయ నమః ఇంద్రాయ నమః ఇంద్రసీతరాయ నమః ఆరాధనాయ నమః పూషాయ నమః శివాయ నమః శివకత్యాయ నమః సత్యాయ నమః విమలాయ నమః పుష్పజన్యాయ నమః దారిద్ర్యనాశిన్యాయ నమః ప్రతిపుష్కరణ్యాయ నమః శాంతాయ నమః శుక్లమాల్యాంబరాయ నమః శ్రీయాయ నమః భాస్కర్యాయ నమః విద్యాయంగరాయ నమః వసుందరాయ నమః ఉదారాంగాయ నమః హరిణ్యాయ నమః హేమమాలిన్యాయ నమః ధనంధాన్యగత్యాయ నమః హృదయాయ నమః క్షేణతమిందుభవే నమః వరలక్ష్మీ నమః వరదుర్గాయ నమః హిరణ్యపురాగారాయ నమః సముద్రదన్యాయ నమః ధ్యాయ నమః మంగళాదేవ్యాయ నమః విష్ణుపక్షస్థలసిద్ధ నారాయణ నమః దారిద్ర్యరంజన సర్వదేవ
नमो दुर्गाय नमः महाकाल्याय नमः ब्रह्मा विष्णुदेवात्मने नमः दुर्गालक्ष्मी संपन्नाय नमः भुवनेश्वर्यै नमः धीमाति नमः नानाविध परिमलपत्रपुष्पपूजां समर्पयामि धूपम् ओम मंत्रपुष्पं राजाधिराजाय प्रसन्नताय नमो वयं वै श्रवणाय कुर्मः कामान् कामकामाय नमः कामेश्वरो वै श्रवणोदातु कुबेराय वै स्वनाय महाराजाय नमः ओं ब्रह्मा ओं वायुः ओं तदात्मा ओं तत्सत्यं ओं तत्सर्वं ओं तत्पुरोगमान्तश्चरति भूतेषु गुहाय विष्णुशतं यज्ञस्वं ऋग्गारस्वं इन्द्रस्वं रुद्रस्वं विष्णुस्वं ब्रह्मस्वं प्रजापतिर्दावः भोज्यो धीरसमुदं ब्रह्मभूर्भुवस्सुरः ईगानसर विद्यानां ईश्वरसर भूतानां ब्रह्माधिपति ब्रह्मन् ब्रह्मा शिवमे असुतदा शिवं वेदोक्तवाक्यविद्या मंत्रों नमस्कार शास्त्रां नमस्कार अपराध नमस्कार पूजां समर्पयामि।